ॐ नमो भगवते श्री आञ्जनेयाय नमः। ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदायकाय नमः। ॐ सीतादेवीनुतप्रदायकाय नमः। ॐ अशोकवनिकादित्रे नमः। ॐ सर्वमयविभञ्जनाय नमः। सर्वबन्धविमुक्ते नमः। ॐ राष्ट्रयुद्धचकाराय नमः। ॐ परिहरिहाराय नमः। परशौर्यविनाशकाय नमः। परमन्तनिकर्ते नमः। परयन्त्रप्रभेदकाय नमः। सर्वग्रह विनाशिने नमः। विभसीन सकृते नमः। सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। मनोजवाय नमः। ॐ पारिजातोत्पलस्थालाय नमः। सर्वमतस्वरूपते नमः। ॐ सर्वतन्त्रस्वरूपिणे नमः। सर्वयन्त्रकाय नमः। कपीश्वराय नमः। महाकाय नमः। सर्वरोगहराय नमः। ॐ ब्रवे नमः। बलसिद्धिकाराय नमः। सर्वविद्यासम्प्रदायकाय नमः। ॐ कपिशेननारकाय नमः। भविष्यत्नारायणाय नमः। कुमारब्रह्मचारिणे नमः। रत्नकुण्डलीदीप्ते नमः। ॐ सञ्चलजालां सनगमनौशिखरजालाय नमः। ॐ गन्धर्वविद्याज्ञानाय नमः। महाबलपराक्रमाय नमः। कारागृहबन्धमोचनाय नमः। प्राज्ञाय नमः। ॐ रामदूताय नमः। प्रतापनाय नमः। वाराय नमः। केशदूताय नमः। सीताशोकनिकरणाय नमः। अञ्जनिगर्भसम्भूताय नमः। बालात्मसन्तुष्याय नमः। ॐ विभीषणप्रियकाय नमः। दशकिलोकुलान्तकाय नमः। लक्ष्मणप्राणदाते नमः। वजकाय नमः। ॐ महादूचे नमः। ॐ चिरञ्जीविने नमः। रामभक्ताय नमः। दैत्यकामतुर्गतकाय नमः। अक्षरभूते नमः। काञ्चनभयाय नमः। पञ्चवक्राय नमः। ॐ महातपसे नमः। लङ्किनिभञ्जनाय नमः। श्रीमते नमः। शिवप्राणभञ्जनाय नमः। ॐ गदवाय शैलाय नमः। लङ्कपुरीविधायकाय नमः। ॐ सुग्रीवसचिवाय नमः। वीराय नमः। शूराय नमः। दैत्यकुलान्तकाय नमः। सुजिताय नमः। महातेजसे नमः। रामचूडमणिप्रदायकाय नमः। ॐ कामरूपिणे नमः। पिङ्गलाक्षाय नमः। मर्दिनिमयपूजिताय नमः। कलिकृतमार्ताण्डमण्डलाय नमः। ॐ विचित्रे नमः। नामसूत्रसान्द्रये नमः। रावणवर्धनाय नमः। ॐ स्फटिकभवाय नमः। वागीशाय नमः। नवव्याकृतपण्डिताय नमः। चतुर्भवे नमः। धीनबान्धवे नमः। महात्मने नमः। ॐ भक्तवत्सलाय नमः। सञ्जीवनिकर्ते नमः। सचिवे नमः। ॐ वाग्मिने नमः। ॐ रुद्राजाय नमः। कामिनीप्रदाय नमः। वरमर्कमर्कटाय नमः। दान्ताय नमः। शान्ताय नमः। प्रसन्नात्मने नमः। शरकण्ठहृदये नमः। ॐ योगिने नमः। रामगजलोलाय नमः। सीतान्वेषपण्डिताय नमः। वज्रष्टाय नमः। वचकाय नमः। रुद्रवीरसमुद्रभवाय नमः। ॐ इन्द्रयुक्तमेकब्रह्मस्यनिकरणाय नमः। ॐ प्राजगविवासिने नमः। शरबन्धभेदकाय नमः। ॐ दशबाहुवे नमः। लोकपूजे नमः। ॐ जाम्बवतिवर्धनाय नमः। असमेत श्रीरामपादसेवधुरन्धराय नमः। आञ्जनेयं महावीरं ब्रह्मविष्णुत्मकं तारणाकं प्रभो शान्तं श्रीरामदूतं नमाम्यहम्। जय श्रीराम।